सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते स गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधिविकारविशेषयोगात् सञ्जायते नलितः गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिःश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदङ्गनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। पुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोतपापनिचयः श्रुतयस्तपांसि ब्रह्मादिकीटपतगावदयश्च जीवाः यद्दत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि। चिन्तामणिप्रकरसद्मसुकल्पवृक्षा लक्ष्यामृतेषु सुरवीरविपालयन्तं लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि। वेणुं वनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्द।